चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि
चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ
चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः
जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया
सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ लीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ लीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ लीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ लीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ लीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपलको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ लीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः
सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः चतुर्भुज जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभ वेदगर्भः चन्द्रसूर्यविलोकलः जगन्नाथ लोकनाथ नीलाद्रिः शरोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगत्तामपालको व्यापी सर्वव्यापी सुरेश्वरः